जय जय श्री सुदर्शना. This is Sri Sharanagati Deepika, Step 1. श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि. पद्मापते स्तुतिपदेन विपच्यमानं पश्यन्त्विह प्रपदन प्रवणामः अन्तः मद्वाक्यसंवलितं अप्यजहत् स्वभावं मान्यं यतीश्वर महानस संप्रदायं नित्यं श्रिया वसुधया च निषेव्यमाणं निर्व्याज निर्भर दयाभरितं विभाति वेदान्तवेद्यमिह वेगवती समीपे दीपप्रकाश इति दैवतम् अद्वितीयं दीपस्त्वमेव जगतां दयिता रुचिस्ते दीर्घं तमः प्रतिनिवर्त्यम् इदं युवाभ्यां स्तव्यं स्तवः प्रियमतः शरणोक्तिवश्यं स्तोतुं भवन्तम् अभिलष्यति जन्तुरेषः पद्माकरादुपगता परिषस्वजे त्वां वेगासरिद्विहरणा कलशाब्धिकन्या आहुस्तदा प्रभृति
दीपसमावभासम् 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 आजानतो मरतक आजानतो मरतक आजानतो मरतक प्रतिमं वपुस्ते प्रतिमं वपुस्ते प्रतिमं वपुस्ते स्वामिन् गभीरसुभगम् स्वामिन् गभीरसुभगम् स्वामिन् गभीरसुभगम् श्रमहारि पुंसाम् श्रमहारि पुंसाम् श्रमहारि पुंसाम् माधुर्यरम्यमनघम् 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 मणिभङ्गदृश्यम् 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 वेगान्तरे वितनुते वेगान्तरे वितनुते वेगान्तरे वितनुते प्रतिबिम्बशोभाम् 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 लक्ष्मीसरः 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 सरसिजाश्रयम् अङ्गकं ते सरसिजाश्रयम् अङ्गकं ते सरसिजाश्रयम् अङ्गकं ते आविश्य धारयसि आविश्य धारयसि आविश्य धारयसि विश्वममुष्ययन्ता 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 शेषीश्रियः पतिः शेषीश्रियः पतिः शेषीश्रियः पतिः अशेषतनुर्निदानम् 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 इत्यादिलक्षणगणैः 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 पुरुषोत्तमं त्वां पुरुषोत्तमं त्वां पुरुषोत्तमं त्वां जानाति यो जगति जानाति यो जगति जानाति यो जगति सर्वविदेशगीतः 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 विश्वं शुभाश्रयवधीश विश्वं शुभाश्रयवधीश विश्वं शुभाश्रयवधीश वपुस्त्वदीयं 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 सर्वा गिरस्त्वयि पतन्ति सर्वा गिरस्त्वयि पतन्ति सर्वा गिरस्त्वयि पतन्ति ततोऽसि सर्वः ततोऽसि सर्वः ततोऽसि सर्वः सर्वे च वेदविधयः सर्वे च वेदविधयः सर्वे च वेदविधयः त्वदनुग्रहार्थाः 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 सर्वाधिकस्त्वमिति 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 तत्त्वविदस्तदाहुः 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 ज्ञानं बलं ज्ञानं बलं ज्ञानं बलं नियमनक्षमताथ वीर्यम् नियमनक्षमताथ वीर्यम् नियमनक्षमताथ वीर्यम् शक्तिश्च तेज इति ते शक्तिश्च तेज इति ते शक्ति
शक्तिश्च तेज इति ते गुणषट्कमाद्यम् सर्वातिशायिनी हिमोपवनेश यस्मिन् अन्तर्गतो जगदिव त्वयि सद्गुणौघः दीपाबभासदयया विधिपूर्वमेतते विश्वं विधाय निगमानपि दत्तवन्तम् शिष्यायिताः शरणयन्ति मुमुक्षवस्त्वाम् आद्यं गुरुं गुरुपरम्परयाधिगम्यम् सत्तास्थितिप्रयतन प्रमुखैरुपात्तम् स्वार्थं सदैव भवता स्वयमेव विश्वम् दीपप्रकाशददिह तदवाप्तये त्वाम् अव्याजसिद्धम् अनपायमुपायमाहुः भोग्यं मुकुन्द गुणभेदम् अचेतनेषु भोक्तृत्वमात्मनि निवेश्य निजेच्छयैव पाञ्चालिकाशुक विभूषण भोगदायी सम्राडिवात्मसमया
सम्राडिवात्मसमया सम्राडिवात्मसमया सह मोदसे त्वं सह मोदसे त्वं सह मोदसे त्वं त्वां मातरं च पितरं त्वां मातरं च पितरं त्वां मातरं च पितरं सहजं निवासं सहजं निवासं सहजं निवासं सन्तः समेत्य शरणं सन्तः समेत्य शरणं सन्तः समेत्य शरणं सुहृदं गतिं च सुहृदं गतिं च सुहृदं गतिं च निस्सीमनित्य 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 निरवद्य सुखप्रकाशं निरवद्य सुखप्रकाशं निरवद्य सुखप्रकाशं दीपप्रकाशसविभूति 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 गुणं विशन्ति गुणं विशन्ति गुणं विशन्ति जन्तोरमुष्य जनने जन्तोरमुष्य जनने जन्तोरमुष्य जनने विधिशम्भुदृष्टौ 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 रागादिनेव रजसा रागादिनेव रजसा रागादिनेव रजसा तमसा च योगः तमसा च योगः तमसा च योगः द्वैपायनप्रभृतयः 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 त्वदवेक्षितानां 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 सत्वं विमुक्तिनियतं सत्वं विमुक्तिनियतं सत्वं विमुक्तिनियतं भवतीत्युषन्ति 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 कर्मस्वनादिविषमेषु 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 समो दयालुः समो दयालुः समो दयालुः स्वेनैव क्लिप्तं स्वेनैव क्लिप्तं स्वेनैव क्लिप्तं अपदेशम् अवेक्षमाणः अपदेशम् अवेक्षमाणः अपदेशम् अवेक्षमाणः स्वप्राप्तये तनुभृतां स्वप्राप्तये तनुभृतां स्वप्राप्तये तनुभृतां त्वरसे मुकुन्द त्वरसे मुकुन्द त्वरसे मुकुन्द स्वाभाविकं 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 तव सुहृत्वमिदं गृह्णन्ति तव सुहृत्वमिदं गृह्णन्ति तव सुहृत्वमिदं गृह्णन्ति निद्रायितान् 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 निगमवर्त्मनि चारुदर्शी निगमवर्त्मनि चारुदर्शी निगमवर्त्मनि चारुदर्शी प्रस्थानशक्तिरहितान्
प्रस्थानशक्तिरहितान् प्रस्थानशक्तिरहितान् प्रतिबोध्य जन्तून् प्रतिबोध्य जन्तून् प्रतिबोध्य जन्तून् जीर्णस्तनन्धय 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 जडान्धमुखानिवास्मान् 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 नेतुं मुकुन्दयतसे नेतुं मुकुन्दयतसे नेतुं मुकुन्दयतसे दयया सह त्वं दयया सह त्वं दयया सह त्वं भक्तिः प्रपत्तिरतवा भक्तिः प्रपत्तिरतवा भक्तिः प्रपत्तिरतवा भगवन्तदुक्तिः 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 तन्निष्ठसंश्रय इतीव तन्निष्ठसंश्रय इतीव तन्निष्ठसंश्रय इतीव विकल्प्यमानं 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 यं कञ्चिदेकं यं कञ्चिदेकं यं कञ्चिदेकम् उपपादयता त्वयैव उपपादयता त्वयैव उपपादयता त्वयैव त्रातास्तरन्त्यवसरे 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 भविनो भवाब्धिं भविनो भवाब्धिं भविनो भवाब्धिं नानाविधैरकपटैः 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 अजहत्स्वभावैः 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 अप्राकृतैर्निजविहार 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 वशेन सिद्धैः वशेन सिद्धैः वशेन सिद्धैः आत्मीयरक्षण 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 विपक्षविनाशनार्थैः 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 संस्थापयस्य नघ संस्थापयस्य नघ संस्थापयस्य नघ जन्मभिराद्य धर्मं जन्मभिराद्य धर्मं जन्मभिराद्य धर्मं निम्नोन्नतानि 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 निखिलानि पदानि गाढं निखिलानि पदानि गाढं निखिलानि पदानि गाढं मज्जन्ति ते मज्जन्ति ते मज्जन्ति ते महिमसाहरशीकरेषु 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 नीरन्ध्रमाश्रयसि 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 नीचजनान् तथापि नीचजनान् तथापि नीचजनान् तथापि शीलेन हन्त शीलेन हन्त शीलेन हन्त
शिशिरोपवनेश्वरत्वम् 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 काशीवृकान्धक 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 शरासनबाणगङ्गा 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 सम्भूतिनामकृति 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 संवदनाद्युदन्तैः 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 स्वोक्त्यम्बरीषभयशाप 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 मुखैश्च शम्भुं मुखैश्च शम्भुं मुखैश्च शम्भुं त्वन्निघ्नमीक्षितवतां त्वन्निघ्नमीक्षितवतां त्वन्निघ्नमीक्षितवताम् इह खः शरण्यः इह खः शरण्यः इह खः शरण्यः क्वासौ विभुः क्वासौ विभुः क्वासौ विभुः क्व वयमित्युपसत्ति भीतान् क्व वयमित्युपसत्ति भीतान् क्व वयमित्युपसत्ति भीतान् जन्तून् क्षणात् जन्तून् क्षणात् जन्तून् क्षणात् त्वदनुवृत्तिषु योग्ययन्ति त्वदनुवृत्तिषु योग्ययन्ति त्वदनुवृत्तिषु योग्ययन्ति सम्प्राप्तसद्गुरुतनोः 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 समये दयाळोः समये दयाळोः समये दयाळोः आत्मावधिर्भवति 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 संस्कृतदीहि क्षणं ते संस्कृतदीहि क्षणं ते संस्कृतदीहि क्षणं ते योग्यं यमैश्च नियमैश्च योग्यं यमैश्च नियमैश्च योग्यं यमैश्च नियमैश्च विधाय चित्तं विधाय चित्तं विधाय चित्तं सन्तोज्जितासनतया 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 स्ववशासु वर्गाः स्ववशासु वर्गाः स्ववशासु वर्गाः प्रत्याहृतेन्द्रियगणाः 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 स्थिरधारणास्त्वां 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 ध्यात्वा समाधियुगलेन ध्यात्वा समाधियुगलेन ध्यात्वा समाधियुगलेन विलोकयन्ति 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 पद्माभिरामवदने क्षण पद्माभिरामवदने क्षण पद्माभिरामवदने क्षण पाणिपादं पाणिपादं पाणिपादं
दिव्यायुधाभरणमाल्य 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 विलेपनं त्वां विलेपनं त्वां विलेपनं त्वां योगेन नाथ योगेन नाथ योगेन नाथ शुभमाश्रयमात्मवन्तः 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 सालम्बनेन परिचिन्त्य सालम्बनेन परिचिन्त्य सालम्बनेन परिचिन्त्य नयान्ति तृप्तिं नयान्ति तृप्तिं नयान्ति तृप्तिं मानातिलङ्घि सुखबोध मानातिलङ्घि सुखबोध मानातिलङ्घि सुखबोध महाम्बुराशौ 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 मग्नास्त्रिसीमरहिते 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 भवतः स्वरूपे भवतः स्वरूपे भवतः स्वरूपे तापत्रयेन विहतिं तापत्रयेन विहतिं तापत्रयेन विहतिं न भजन्ति सन्तः न भजन्ति सन्तः न भजन्ति सन्तः संसारघर्मजनितेन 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 समाधिमन्तः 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 धीसंस्कृतान् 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 विदधतामिह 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 कर्मभेदान् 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 शुद्धं जिते शुद्धं जिते शुद्धं जिते मनसि चिन्तयतां स्वमेकं मनसि चिन्तयतां स्वमेकं मनसि चिन्तयतां स्वमेकं त्वत्कर्मसक्तमनसां त्वत्कर्मसक्तमनसां त्वत्कर्मसक्तमनसाम् अपि चापरेषाम् अपि चापरेषाम् अपि चापरेषाम् सूते फलान्यभिमतानि सूते फलान्यभिमतानि सूते फलान्यभिमतानि भवान् प्रसन्नः भवान् प्रसन्नः भवान् प्रसन्नः उद्बाहुभावम् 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 अपहाय यथैव खर्वः अपहाय यथैव खर्वः अपहाय यथैव खर्वः प्रांशुफलार्थं प्रांशुफलार्थं प्रांशुफलार्थम् अभियाचति योगी चिन्त्य अभियाचति योगी चिन्त्य अभियाचति योगी चिन्त्य एवं सुदुष्करमुपाय एवं सुदुष्करमुपाय एवं सुदुष्करमुपाय
गणं विहाय गणं विहाय गणं विहाय स्थाने निवेशयति स्थाने निवेशयति स्थाने निवेशयति तस्य विचक्षणस्त्वां तस्य विचक्षणस्त्वां तस्य विचक्षणस्त्वां नित्यालसार्हमभयं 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 निरपेक्षमन्यैः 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 विश्वाधिकारं विश्वाधिकारं विश्वाधिकारम् अखिलाभिमतः प्रसूतिम् अखिलाभिमतः प्रसूतिम् अखिलाभिमतः प्रसूतिम् शिक्षाविशेषसुभगं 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 व्यवसायसिद्धाः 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 सत्कुर्वते त्वयि मुकुन्द सत्कुर्वते त्वयि मुकुन्द सत्कुर्वते त्वयि मुकुन्द षडङ्गयोगं षडङ्गयोगं षडङ्गयोगम् त्वत्प्रातिकूल्यविमुखाः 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 स्फुरदानुकूल्याः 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 कृत्वा पुनः कृपणतां कृत्वा पुनः कृपणतां कृत्वा पुनः कृपणतां विगतातिशङ्काः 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 स्वामिन् भव स्वयं स्वामिन् भव स्वयं स्वामिन् भव स्वयं उपाययितीरयन्तः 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 त्वय्यर्पयन्ति निजभारं त्वय्यर्पयन्ति निजभारं त्वय्यर्पयन्ति निजभारम् अपारशक्तौ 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 अर्थान्तरेषु विमुखान् अर्थान्तरेषु विमुखान् अर्थान्तरेषु विमुखान् अधिकारहानेः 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 श्रद्धादनान् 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 त्वदनुभूतिविलम्बभीतान् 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 दीपप्रकाशलभसे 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 शुचिरात्कृतीव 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 न्यस्तात्मनस्तव पदे न्यस्तात्मनस्तव पदे न्यस्तात्मनस्तव पदे निभृतान् प्रपन्नान् निभृतान् प्रपन्नान् निभृतान् प्रपन्नान् मन्त्रैरनुश्रवमुखेषु मन्त्रैरनुश्रवमुखेषु मन्त्रैरनुश्रवमुखेषु
अधिगम्यमानैः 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 स्वाधिक्रियासमुचितैः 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 यदि वान्यवाक्यैः यदि वान्यवाक्यैः यदि वान्यवाक्यैः नाथ त्वदीयचरणौ नाथ त्वदीयचरणौ नाथ त्वदीयचरणौ शरणं गतानां शरणं गतानां शरणं गतानां नैवायुतायुतकला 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 अप्यपरैरवाप्या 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 दत्ताः प्रजाजनकवत् दत्ताः प्रजाजनकवत् दत्ताः प्रजाजनकवत् तव देशिकेन्द्रैः तव देशिकेन्द्रैः तव देशिकेन्द्रैः पत्याभिनन्द्य भवता पत्याभिनन्द्य भवता पत्याभिनन्द्य भवता परिणीयमानाः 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 मध्ये सतां मध्ये सतां मध्ये सतां महितभोगविशेषसिद्ध्यै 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 माङ्गल्यसूत्रमिव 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 बिभ्रति किङ्करत्वं बिभ्रति किङ्करत्वं बिभ्रति किङ्करत्वम्